कृत्स्नायताय धावते सत्त्वानां पदाये नमो नमः सहामानाय निव्याधिना व्याधिनीनां पदाये नमः नमः ककुभाय निषङ्गिणे स्तेनानां पदाये नमो नमो निचेरवे परिचरायारण्यानां पदाये नमः नमो वञ्चते परिवञ्चते स्थायूनां पदाये नमो नमो निषङ्गिणादिषुधिमते तस्काराणां पदाये नमः नमः श्रीकायेभ्यो दिघाग्र्यसद्धो मुष्णतां पदाये नमो नमो श्रीमद्भ्यो नक्तञ्चलभ्यो विकृन्तानां पदाये नमः नमः पुष्णीषिणे गिरिचलाय कुलुञ्चानां पदाये नमो नमः विषुमद्भ्यो धन्वादिभ्यश्च भो नमः नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च भो नमो नमः आयच्छद्भ्योऽस्यभ्यश्च भो नमः नमो विसृजद्भ्यो विद्यद्भ्यश्च भो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च भो नमः नमः शयानेभ्य आसीनेभ्यश्च भो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च भो नमः नमः सभाभ्यः सभापतिभ्यश्च भो नमो नमो श्वेभ्यो श्वापतिभ्यश्च भो नमः नमः आव्याधिनीभ्यो विलिध्यन्तीभ्यश्च भो नमो नमः उगानाभ्यस्त्रिग्रहणीभ्यश्च भो नमः नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो प्रातेभ्यो प्रातापतिभ्यश्च भो नमः नमो वृत्सेभ्यो वृत्सापतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमः नमः सेनाभ्यः सेनानिभ्यश्च भो नमो नमो रथिभ्यो अर्षेभ्यश्च भो नमः नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च भो नमो नमो महद्भ्यो अर्भकेभ्यश्च भो नमः नमस्तक्षभ्यो रसकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमः नमो निषादेभ्यः पुञ्जिष्ठेभ्यश्च भो नमो नमः श्वणिभ्यो मृगयुभ्यश्च भो नमः नमः श्वभ्यः स्वपातिभ्यः
श्लोक्याय चावसान्याय च नमः उर्वर्याय च कल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरासाय च नमः शूराय चापभेदिने च नमो बिल्विने च कवचिने च नमो वर्मिणे च वरूचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रभृशाय च नमो निषङ्गिणे च शुधिमते च नमस्तीक्ष्णे शावे च युधिने च नमः स्वायुधाय च सुधन्वाणे च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीत्याय च नमः कुल्याय च सहस्याय च नमो नादेयाय च वैशन्ताय च नमः कोक्याय च भट्याय च नमः ईर्ध्याय च पत्याय च नमो मेध्याय च विद्युत्याय च नमो वश्याय च वश्याय च नमो वात्याय च लेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गवे च पशुपताय च नमः उग्राय च भीमाय च नमोऽग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवताराय